काशीपञ्चकम् उपजानीच्छन्द मनोनिवृत्तिः परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च ज्ञानप्रवाह विमलादिगङ्गा सा काशिकाहं निजबोधरूपा यस्यामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं सच्चित्सुखैका परमात्मरूपा सा काशिकाहं निजबोधरूपा इन्द्रव्रजाच्छन्द कोशेषु पञ्चस्वधिराजमाना बुद्धिर्भवानी प्रतिदेहगेहं साक्षी शिवः सर्वगतोऽन्तरात्मा सा काशिकाहं निजबोधरूपा अनुष्टुप् छन्द काश्यां हि काश्यते काशी काशी सर्वप्रकाशिका सा काशी विदिता येन तेन प्राप्ता हि काशिका सक्तरा छन्द काशी चेत्रं शरीरं त्रिभुवनजननी व्यापिनी ज्ञानगङ्गा भक्ति श्रद्धां गयेयं निजगुरु चरणध्यानयोगः प्रयागः विश्वेशोऽयं तुरीयः सकलजन मनस्साक्षी भूतोऽन्तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्थमन्यत् किमस्ति इति श्रीमद् शङ्कराचार्यविरचितं काशीपञ्चकं समाप्तम्।